ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಶ್ರೀ ಅನಂತ ಪದ್ಮನಾಭ ದೇವರು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಒಂದು ರೂಪ ಅವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾವು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಶ್ರೀ ಅನಂತ ಪದ್ಮನಾಭ ಮಂಗಳ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾ ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಕಲ ಕಷ್ಟ ಕಾರ್ಪಣ್ಯಗಳು ನಿವಾರಣೆಯಾಗುತ್ತವೆ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ ಭವಸಾಗರದಿಂದ ಈ ಮಂತ್ರ ಪಾರು ಮಾಡುತ್ತದೆ ಪುತ್ರ ಪೌತ್ರಾದಿ ವೃದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಅಶಾಂತ ಮನಸ್ಸು ಶಾಂತವಾಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಚರ್ಮದಲ್ಲಿ ಗಾಯವಾಗಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಎಕ್ಕದ ಹಣ್ಣೆಲೆಗಳನ್ನು ತೆಗೆದುಕೊಂಡು ಬಂದು ಅವುಗಳನ್ನು ನೆರಳಿನಲ್ಲಿ ಒಣಗಿಸಿಕೊಳ್ಳಿ ನಂತರ ಕುಟ್ಟಿ ಈ ಎಲೆಗಳ ಚೂರ್ಣವನ್ನು ತಯಾರಿಸಿ ಈ ಚೂರ್ಣಕ್ಕೆ ಸ್ವಲ್ಪ ಕೊಬ್ಬರಿ ಎಣ್ಣೆ ಹಾಗೂ ಸ್ವಲ್ಪ ಕಹಿಬೇವಿನ ಎಣ್ಣೆಯನ್ನು ಹಾಕಿ ಪೇಸ್ಟನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ ಈ ಪೇಸ್ಟನ್ನು ಗಾಯ ಇರುವ ಜಾಗಕ್ಕೆ ಹಚ್ಚಿಕೊಳ್ಳಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಗಾಯ ಗುಣಮುಖವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಅನಂತ ಪದ್ಮನಾಭ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् पद्मना चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् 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 चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र पौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वर मुखैः सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्र सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गळम् चतुर्मुखेश्वरमुखैः पुत्रपौत्रादिशालिने सदा सम्मोहनायास्तु पद्मनाभाय मङ्गलम्